रामायणं बालकाण्डं अथ द्वादशः सर्गः। ततः काले बहुतीथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुमनोऽभवत्। ततः प्रणम्य शिरसा तं विप्रं देववर्णितं यज्ञाय वरयामास सन्तानार्थं कुलस्य च। तथेति च स राजानमुवाच वसुधाधिपं संभारः संभ्रियन्तां ते तुरगश्च विमुच्यतां सरय्याश्च उत्तरे तीरे यज्ञभूमिर्विधेयतां। ततो व्रवीन् नृपो वाक्यं ब्राह्मणान् वेदपारगान् सुमन्त्रावाहय क्षिप्र मृत्विजो ब्रह्मवादिनः सुयज्ञं वामदेवं च जावालीमथ काश्यपं पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमः। ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत् सतान् सर्वान् समस्तान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं लक्षणं वचनब्रवीत्। मम तातप्यमानस्य पुत्रार्थं नास्ति वै सुखं पुत्रार्थं हयमेधेन यक्ष्यामीति मतिर्मम। तदहं यष्टुमिच्छामि हयमेधेन कर्मणा ऋषिपुत्र प्रभावेण कामान् प्राप्स्यामि चाप्यहम्। ततः स्वाधीते तद्वाक्यं ब्राह्मणः प्रत्यपूजयन् वसिष्ठ प्रमुखः सर्वे पार्थिवस्य मुखाच्युतं ऋष्य शृङ्गो पुरोज्ञाश्च प्रत्युर्चनुर्पतिं तदा संभारः संभ्रियन्तां ते तुरगश्च विमुच्यतां सरय्याश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। सर्वथा प्राप्सेसे पुत्रांश्चतुरो मीतविक्रमान् यस्य ते धार्मिकी बुद्धि रियं पुत्रार्थमागता। ततः प्रीतो भवद् राजा श्रुत्वा तु द्विजभासितम् आमत्या न ब्रवीद् राजा हर्षेणेदं शुभाक्षरं गुरूणां वचनात् शीघ्रं संभारः संभ्रियन्तु मे समर्थाधिष्ठितश्चाश्च सोपाध्यायो विचुत्यताम् सरयाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां शान्तयश्चाभिर्वर्धन्तां यथा कल्पं यथा विधि शक्यः कर्तुमयं यज्ञः सर्वेणापि महिक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे। छिद्रं हि मृगयन्ते ते विद्वांसो ब्रह्मराक्षसः विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति। तद् यथा विधिपूर्वं मे क्रतुरेष समाप्यते तथा विधानं क्रियतां समर्थः करणेष्विह। तथेति च ततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यं यथा ज्ञप्तमकुर्वत। ततो द्विजास्ते धर्मज्ञमस्तु वन् पार्थिववर्षभम् अनुज्ञातास्तः सर्व पुनर्जग्मुर्यथागतम्। गतेषु तेषु विप्रेषु मन्त्रिणस्तानराधिप विसर्जयित्वा स्वं वेश्म प्रविवेश महामतिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्वादशः सर्गः।